दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचयन् अञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेगं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याजसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां सदृप्यन् यस्मादर्पात् त्रिपदपरिपूर्त्य क्षमक्षेपवादान् बन्धं चासावगमददर्होऽपि गाढोपशान्त्यै पादत्रय्याय दिनमुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेथतोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिन प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याजत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वम् निस्सन्देहं दिदिकुलपतौ त्वय्यशेषार्पणं तत् व्यादन्वाने मुमुचुऋषय सामरा पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगदं पुण्डरीकोद्भवोऽसौ कुण्ठितोयै असि च दपुनात् यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् फेरीं निघ्नन् भुवनमचर जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेदैर्भवदनुचरैः सङ्गदा भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेथ पातालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादीः तार्तीगं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् इत्यकम्बं वदन्तम् प्रह्लादस्तं स्वयमुपगदो मानयन्नस्तवीत्वाम् दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैर्लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्दानितमखबर पाहि वातालयेश सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।